अथ 13अधिकशततमः सर्गः। ततः शिरसि कृत्वा तु पादुके भरतस्तदा आरुरोहरथम् भ्रष्टः शत्रुघ्नसहितस्तदा वसिष्ठो वामदेवश्च जाबालिश्च दृढव्रतः अग्रतः प्रययुः सर्वे मन्त्रिणो मन्त्रपूजिताः मन्दाकिनीम् नदीम् रम्याम् प्राङ्मुखास्ते ययुस्तदा प्रदक्षिणम् च कुर्वाणाश्चित्रकूटम् महागिरिम् पश्यन् धातुसहस्राणि रम्याणि विविधानि च प्रययौ तस्य पार्श्वेन ससैन्यो भरतस्तदा अदूराच्चित्रकूटस्य ददर्श भरतस्तदा आश्रमम् यत्र समुनिर्भरद्वाजः कृतालयः सतमाश्रममागम्य भरद्वाजस्य वीर्यवान् अवतीर्य रथात् पादौ ववन्दे कुलनन्दनः ततो हृष्टो भरद्वाजो भरतम् वाक्यमब्रवीत् अपि कृत्यम् कृतम् तात रामेण च समागतम् एवमुक्तः स तु ततो भरद्वाजेन धीमता प्रत्युवाच भरद्वाजम् भरतो धर्मवत्सलः स याच्यमानो गुरुणा मया च दृढविक्रमः राघवः परमप्रीतो वसिष्ठम् वाक्यमब्रवीत् पितुः प्रतिज्ञाम् तामेव पालयिष्यामि तत्त्वतः 14 हि वर्षाणि या प्रतिज्ञा पितुर्मम एवमुक्तो महाप्राज्ञो वसिष्ठः प्रत्युवाचः वाक्यज्ञो वाक्यकुशलम् राघवम् वचनम् महत् एते प्रयच्छ संहृष्टः पादुके हेमभूषिते अयोध्यायाम् महाप्राज्ञयोगक्षेमकरो भव एवमुक्तो वसिष्ठेन राघवः प्राङ्मुखस्थितः पादुके हेम विकृते मम राज्यायते ददौ निवृत्तोऽहमनुज्ञातो रामेण सुमहात्मना अयोध्यामेव गच्छामि गृहीत्वा पादुके शुभे एतच्छ्रुत्वा शुभम् वाक्यम् भरतस्य महात्मनः भरद्वाजः शुभतरम् मुनिर्वाक्यमुदाहरत् नैतच्चित्रम् नरव्याघ्रे शीलवृत्तविदाम्बरे यदार्यम् त्वयि तिष्ठेत्तु निम्नोत्सृष्टमिवोदकम् अनृणः स महाबाहुः पिता दशरथस्तव यस्य त्वमीदृशः पुत्रो धर्मात्मा धर्मवत्सलः तमृशन्तु महाप्राज्ञमुक्तवाक्यम् कृताञ्जलिः आमन्त्रयितुमारेभे चरणावुपगृह्य च ततः प्रदक्षिणम् कृत्वा भरद्वाजम् पुनः पुनः भरतस्तु ययौ श्रीमानयोध्याम् सह मन्त्रिभिः यानैश्च शकटैश्चैव हयैर्नागैश्च सा चमूः पुनर्निवृत्ता विस्तीर्णा भरतस्यानुयायिनी ततस्ते यमुनाम् दिव्याम् नदीम् तीर्त्वोर्मिमालिनीम् ददृशुस्ताम् पुनः सर्वे गङ्गाम् शिवजलाम् नदीम् ताम् रम्यजलसम्पूर्णाम् सन्तीर्य सह बान्धवः शृङ्गवेरपुरम् रम्यम् प्रविवेश ससैनिकः शृङ्गवेरपुराद्भूय अयोध्याम् सन्ददर्शः अयोध्याम् तु तदा दृष्ट्वा पित्रा भ्रात्रा विवर्जिताम् भरतो दुःखसन्तप्तः सारथिम् चेदमब्रवीत् सारथे पश्य विध्वस्ता अयोध्या न प्रकाशते निराकारा निरानन्दा दीना प्रतिहतस्वना इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 13अधिकशततमः सर्गः।